अथ श्रीपुरुषोत्तमक्षेत्रमहात्म्यम् स्कन्दपुराणान्तर्गतम् तृतीयोऽध्यायः मार्कण्डेयचरितः त्रिपुरन्तकारि भानुः शशीभूमि सुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः कुर्वन्तु सर्वे मम सुप्रभातम्। भृगुवसिष्ठक्रतुरङ्गिराश्च मनुः पुलस्त्य पुलहश्च गौतमः रभ्यामरिचिश्च्यवनस्य वक्ष्यः कुर्वन्तु सर्वे मम सुप्रभातम्। सनत्कुमारः शनकः शनन्दन सनातन अप्याशुरिपिङ्गलौ च सप्तस्वरा सप्तरसातलानि कुर्वन्तु सर्वे मम सुप्रभातम्। सप्तार्णवः सप्तकुलाचलाश्चलाश्च सप्तर्षयूदीपवनानि सप्त भूरादिकृत्वा भुवनानि सप्त कुर्वन्तु सर्वे मम सुप्रभातम्। अश्वत्थामा बलिप्यास हनुमांस विभीषण कृपः परशुरामश्च सप्तैति चिरजीविनः सप्तीतान् संस्मरे नित्यं मार्कण्डेयमथाष्टममम् जीवेत् वर्षशतं सोऽपि सर्वव्याधिविवर्जितः सर्वव्याधिविवर्जितः। अथ मार्कण्डेयचरिते माता लक्ष्मी अकथयत्, हे सूर्यपुत्र, विष्णुः सान्निध्यलाभात् तव मनसि शुभबुद्धिः सञ्जाता। अधुना भवता जिज्ञासमानानां पुरुषोत्तमक्षेत्रस्य गुप्तस्थानानां महात्म्यविषये कथयामि। शृणु, यत्तु मया विष्णु वक्षस्थले स्थित्या सत्या दृष्टं, मया दृष्टा प्रलयकाले यदा जगदिदं जलमयं सञ्जातं तदा मया साकं केवलं श्रीक्षेत्रं पुरुषोत्तमक्षेत्रं वा विद्यमानम् आसीत्। अस्मिन् समये मुकुण्डस्य पुत्रः सप्तकल्पजीवी मार्कण्डेय ऋषिः प्रलयजले भासमानसन् आगत्य अस्मिन् पुरुषोत्तमक्षेत्रे स्थितं वटवृक्षं दृष्ट्वा तस्य मूलम् अन्विष्टं प्रारब्धवान्। अस्मिन् समये
मार्कण्डेय ऋषिः एकस्य बालकस्य वाणीं श्रुतवान्। हे मार्कण्डेयः, शुकं परित्यज्य मत्समीपम् आगच्छ, अचिरं तव दुःखं दूरीभविष्यति। इदं पुरुषोत्तमक्षेत्रं प्रलयजले निमज्जितं न भवति, नौका इव भवार्णवतरणे सहायकं च भवति। यूपशत्रुषः दृश्यमान अयं वटवृक्षः स्वयं विष्णुः कलेवररूपेण विद्यमानः वर्तते। महाप्रलयवायुना तस्य शाखा विनष्टा न भवति। मुनिवरः मार्कण्डेय महर्षि वृक्षस्य अध उपविशन् चिन्तयितुं प्रारब्धवान्। प्रलयजले स्थावरजङ्गमः सर्वे विनष्टाः सञ्जायन्ति, परन्तु पुरुषोत्तमक्षेत्रस्थवटवृक्ष अयं सुस्थिरः सन्तिष्ठति। इत्थं यदा सः चिन्तयति तदा पुनर्वारम् एकस्य बालकस्य वाणीं श्रुत्वा ऋषिः इतस्ततः चकितः सन् द्रष्टुं प्रारभत। सम्मुखे शङ्खचक्र गदापद्म धारयन् वक्षस्थले कमलां नित्यम् अवस्थापयन्तं भगवन्तं श्रीजगन्नाथं दृष्ट्वा प्रलयजलेन वातेन च श्रान्तक्लान्तसन् महर्षिमार्कण्डेय परमं सन्तोषं सम्प्राप्य प्रणामपूर्वकं स्तुतिं कर्तुं प्रारभत। हे प्रभो, यस्य पादपद्मदर्शनं ब्रह्मा इन्द्रः रुद्रः चन्द्रः इति एतेषां कृते दुर्लभं, तस्य महत्सम्पदः दर्शनेन ममादृशेन दिनजनेन किं वा पुनः दुःखम् अस्मिन् संसारे स्यात्। अद्य यावत् भवतः नामानि भजनं न कुर्वन् नानाविधदुःखकष्टानि मया सोढं, हि तया सागर भजन पूजन हिने अस्मिन् अधमे दयस्व, अस्मिन् अधमे भवान् दयस्व। लाभनिमित्तं ब्रह्मादि देवगण अस्मिन् मुक्तिलाभनिमित्तं ब्रह्मादि देवगण अस्मिन् पादपद्मनः सेवार्थम् आशायि, यस्याङ्गात् विश्वब्रह्माण्डः उत्पन्न सन् कोटिशतगुणः विस्तृतः भवन्ति। सृष्टिस्थितिलयप्रभृतीनां संसारलीला यस्मात् प्रकाशमाना सञ्जायते। हे प्रभो, हे विभो, त्वमेव विष्णुरूपेण प्रसिद्ध अस्ति, यथा सुवर्णनिर्मितहारकङ्कणकर्णवतंशप्रभृति नाम्ना भिन्ने सति प्रत्येकः सुवर्णः, तथैव सूर्ये जले प्रतिबिम्बिते सति यथा ननाविधरूपाणि धारयित्वा। अपारशक्तिसम्पन्नशनपि धारयित्वा तिष्ठति, तथापि अयं भगवान् अपारशक्तिसम्पन्नशन् अपि अद्वैतब्रह्मस्वरूपः कामवासनाशून्यः निर्गुणः निराकारः रूपशून्य च अयं महाप्रभु परमेश्वरः। जीवदुःखस्य विनाशाय युगे युगे भवान् शरीरं धारयति स्म, कदापि अहम् आत्मज्ञानेन भवतः पदसेवां न कृता। अस्मात् कारणात् तरुणदुर्दशं च अनुभवामि, हि कृपानिधे इमम् अधवं दयस्व रक्षस्य। सत्त्वरजतमस्वरूपः प्रकृत्यातीत भवान् अस्य निखिलस्य विश्वजगतः सृष्टितिथिकारणस्वरूपं महत्प्रभृतिचतुर्विंशतितत्त्वानामपि भवान् कारणभूतः। हे सर्पव्यापक, हे परम ब्रह्म, भवानेव चराचरविश्वस्य हेतुभूतः प्रतीकस्वरूपश्च। हे लक्ष्मीपते, अस्यां वात्यसृजनवेलायां प्रलयकाले च अहम् अतीव दुःखितः सन् भवपारावरे निमज्यमानः अस्मि। हे जनार्दन, मत्समीपे काञ्चित् कृपादृष्टिं निक्षेपतु, जन्ममृत्युचक्रात् उद्धरितुं
प्रयासं कुरु एवं प्रार्थिते सति कृपादृष्ट्या निरीक्ष्य सुमधुरस्वरेण महाप्रभु कथयितुं प्रारब्धवान् मां विस्मृत्य दीर्घदिनं चापत् तपस्या कारणात् त्वं दीर्घायुक्तः सञ्जातः। अधुना भवान् अस्य वटवृक्षस्य ऊर्ध्वशाखायां पत्रपरि स्वयं बालकृष्णस्य शयनं द्रष्टुं पारयिष्यति। हे तपोधन, भवान् तस्य बालकृष्णस्य मुखमार्गेण प्रविशतु। एतत् श्रुत्वा महर्षि मार्कण्डेयः निर्भयं सविस्मयं तं वृक्षम् आरुह्य वृक्षाग्रस्थितपत्रे शयानस्य बालकृष्णस्य मुखगह्वरे प्रविष्टवान्। कण्ठनालं प्रदाय उदरे यदा प्रविष्ट सञ्जात तदा देवताः गन्धर्वः ब्रह्मादिदिक्पालः किन्नराः राक्षसः ऋषयः देवर्षयः नानातीर्थानि नदनत्यः पर्वतः काननानि ग्रामः नगरपुरादयः शोभमानाः समग्र विश्वेन सह चतुर्दश भुवनानि तलातल वितल सप्त पातालानि बहुमूल्यमणि सुशोभिता सहस्रम नाग नागांगना सहस्रम फणा मंडितम अनंत देवम दृष्ट्वा महर्षि प्रणिपातम महर्षि मार्कण्डेयः प्रणिपातम अकौरत। उदरे भ्रमन् सन् गुरुशिष्यान् अपश्यत्। इतस्तत भ्रमन् कश्चित् आदि अन्त न सम्प्राप्य उदरात् प्रत्यावर्तनं कृत्वा बहिर्देशे लक्ष्मीनारायणं दृष्टवान्। प्रणामपूर्वकं च अकथयत्, हे प्रभ, महाप्रलयसमये पुनः सृष्टि कीदृशी इयम् अवस्था, भवतः माया किमपि बद्धुं न पारयति। भगवान् अकथयत्, हे तपोधन, इदं पुरुषोत्तमो क्षेत्रं नित्यं शाश्वतम् एव। अस्मिन् पुरुषोत्तमक्षेत्रे सृष्टितिथि प्रलयस्य नरकस्य वा शङ्का न वर्तते। मां मुक्तिदाता इति मन्यमानः य अस्मिन् पुरुषोत्तमक्षेत्रे प्रविशति स तस्य गर्भरूपनरकयातना दूरीभवति। भगवत आज्ञां सम्प्राप्य महामुनि मार्कण्डेय अन्यत् क्षेत्रं न गन्तुम् अत्र पुरुषोत्तम क्षेत्रे चिरं निवस्तुं च स्थिरीकृतवान्। महर्षि अकथयत्, हे प्रभ, अहं कदापि मृत्यः अधीनतां न स्वीकरिष्यामि। श्रीमन्नारायण अकथयत्, हे मार्कण्डेय, महाप्रलयस्य अवसानपर्यन्तम् अहम् अस्मिन् पुरुषोत्तमक्षेत्रे स्थास्यामि। प्रलयशेषे त्वत्कृते एकं पुण्यतीर्थसर्चनं करिष्यामि, यत्र शिवं तपस्या सन्तोषयन् मृत्युञ्जयी भवितुं समर्थ भविष्यति। माता लक्ष्मीः यमराजं पुनर्वारं कथयति यत् एवं वटवृक्षस्य वायुकणे गर्तं कुर्वन् तत्र तपश्चरणं कुरु, येन मृत्युञ्जयी भविष्यति। अतः परम् अस्य गर्तस्य नाम परवर्तिसमये मार्कण्डेयसरोवरः सञ्जातः, यस्मिन् स्नात्वा सदाशिवदर्शनेन अश्वमेधयज्ञस्य फलप्राप्तिः भवति। श्रीलक्ष्मी अकथयत् यत् समुद्रपर्यन्तं सुविस्तृतपञ्चकोशपरिमित सुवर्णवालुकाराशिविमण्डित नीलसुन्दरपर्वतसुशोभिते अस्मिन् क्षेत्रे द्विकोशपर्यन्तं स्थानम् अतीव पवित्रं श्रेष्ठं च। साक्षात् नारायणरूपी विश्वेश्वर यमदेव भीतिनिवारक जमेश्वरः च अत्र विराजते। विषयवासनात्यागपूर्वकं श्रीजगन्नाथोपासनया यमेश्वरं यः मनुष्यः अर्चयति पश्यति च सः कटिशिवलिङ्गपूजनस्य फलं प्राप्नोति। वन्दे श्रीपुरुषोत्तमम् ओ